आदित्यहृदयम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतैश्च समागम्य द्रष्टुं रणम् उपगम्याब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् ऋन्वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकां पाति गभस्तिभिः एष ब्रह्मा च विष्णोश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदाकालो यमः सोमो ह्यपाम्पतिः पितरो वसवासाद्यः अश्विनो मरुतो मनुः वायुर्वह्नि प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भु स्त्वष्टा मार्तण्डकोशुमान् हिरण्यगर्भः शिशिरः स्तपनो हस्करो रविः अग्निगर्भोदिते पुत्र शङ्खशिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुषामपराङ्गः घनवृष्टिरपां मित्रो विन्ध्यं विधिप्लवङ्गमम् आपतिमण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वभवोद्भवः नक्षत्रग्रहतारणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशाञ्च्युतेशाय
सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मीतात्मने कृतघ्नघ्नाय देवाय ज्योतिषांपतये नमः तप्तचामिकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तमेष सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभिस्तिभिः एष सप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः फलश्रुतिः एनमापत्सु कृच्छेषु कान्तरेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वां युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवं मुक्त्वा ततोऽगस्त्यो जगांस यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्वेदं परं हर्षं वाप्तवान् तेराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य ह्यष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविरवनिरीक्ष्य रामं मुदितमनः परमं प्रयस्यमाणः निश्चरपतिसंक्षय विदित्वा सुरगणामध्यगतो वचस्तवरेति